इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। बिहारराज्ये श्वः 20 जनपदानां 22,000 आसनेषु विधानसभा निर्वाचनस्य द्वितीयान्तिमचरणाय मतदानं भविष्यति। निर्वाचनद्वन्द्वे तावत् 2,1300 प्रत्याशिनः प्रतिस्पर्धिष्यन्ति। रक्षामन्त्रिणा राजनाथसिंहेन अद्य प्रोक्तं यत् भारतेन 2000तमस्य चतुर्विंशे पञ्चविंशे च वर्षे प्रायः 1,50,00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 0 रक्षोत्पादनं स्वायत्तीकृतम्। केन्द्रीय गृहमन्त्री एवं सहकारिता मन्त्री अमितशाहः 25,200तमस्य सहकारी कुम्भस्य उद्घाटनम् अकरोत्। जम्मूकश्मीर हरियाणा आरक्षकैः एकस्मिन् संयुक्ताभियाने हरियाणा राज्यस्य फरीदाबाद नगरात् विस्फोटकानि शस्त्राणि च अधिगृहीतानि, मुख्यारोपी च निगडितः। अपि च हॉकी इंडिया इत्यनेन अद्य आगामि महिला कनिष्ठ हॉकी विश्वचषक क्रीडायाः कृते 20 सदस्यात्मकस्य दलस्य घोषणा कृता। अथ वार्ताः विशदीकृत्य। बिहारराज्ये श्वः 20 जनपदानां 22,000 आसनेषु विधानसभा निर्वाचनस्य द्वितीयान्तिमचरणाय मतदानं भविष्यति। स्वतन्त्र निष्पक्ष शान्तिपूर्ण मतदानाय च भारतनिर्वाचनायोगेन सर्वेऽपि प्रबन्धनोपायाः प्रकल्पिताः। अस्मिन् चरणे भारत नेपाल सीम्नि संलग्नेषु निर्वाचनक्षेत्रेषु सहैव सीमाञ्चल मगध शाहाबाद कोसी मिथिलाञ्चलादिषु क्षेत्रेषु मतदानं भविष्यति। श्वस्तने मतदाने 3.7 कोट्यधिक मतदातारः 37,100 महिला प्रत्याशिभिः सह 2,1300 प्रत्याशिनां निर्वाचन भाग्यं निर्णेष्यन्ति। अधिकांशेषु निर्वाचनक्षेत्रेषु एनडीए सहैव महागठबन्धनस्य प्रत्याशिनां मध्ये साक्षात् प्रतिस्पर्धा वर्तते। मतदानं प्रातः 7 सायं 6 यावत् प्रचलिष्यति। यद्यपि सुरक्षाकारणतः 7 विधानसभाक्षेत्रेषु सहैव केषुचित् मतदानकेन्द्रेषु च मतदानं तावत् सायं 5 समाप्तिमेष्यति। मतदानप्रक्रियायाः निरन्तरं पर्यवेक्षणं सुनिश्चेतुं सर्वेषु मतदानकेन्द्रेषु वेबकास्टिंग व्यवस्था कृता अस्ति। निर्वाचनायोगेन सम्पूर्ण निर्वाचनप्रक्रियायाः पर्यवेक्षणाय पटनानगरे एकम् अत्याधुनिकं नियन्त्रणकेन्द्रं संस्थापितम्। 95,500 मतदानकेन्द्राणां प्रबन्धनं पूर्णतया महिलाभिः करिष्यते। सहैव 21 दिव्याङ्गजन मतदानकेन्द्राणां सञ्चालनं दिव्याङ्गकर्मचारिभिः करिष्यते। एतदतिरिच्य 16,300 आदर्शमतदानकेन्द्राणि अपि स्थापयिष्यन्ते। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य लुआण्डानगरे स्थितायां राष्ट्रियसभायाम् अंगोलादेशस्य सांसदान् सम्बोधयिष्यति। राष्ट्रपतिना ह्यः कथितमासीत् यत् विश्वस्य बृहत्तमलोकतान्त्रिकदेशत्वेन भारतेन अंगोलादेशेन सह संसदीयसहयोगस्य संवर्धनम् आशास्यते। सा लोकतान्त्रिकसंस्थानां पारस्परिक आदानप्रदानमाध्यमेन परस्परानुभवमाध्यमेन च अधिगमाय बलं प्रायच्छत्। अत्रावसरे राष्ट्रपतिः मुर्मुः अंगोलादेशे स्थितैः भारतीयसमुदायस्य सदस्यैः सहापि वार्तालापं साधयिष्यति। श्रीमुर्मुः ह्यः स्वकीयेन अंगोला देशस्य समकक्षेण जोआओ लोरेंसो इत्यमुना सह व्यापकचर्चां कृतवती। उभावपि नेतारौ द्विपक्षीयसहयोगं दृढीकर्तुं मिलित्वा कार्यं सम्पादयितुं च सहमतिं प्रकटितवन्तौ। राष्ट्रपति लोरेंसो के साथ मेरी विस्तृत वार्ता के दौरान हमें द्विपक्षीय संबंधों के सभी पहलुओं पर चर्चा करने और क्षेत्रीय सहयोग को और मजबूत करने का अवसर प्राप्त हुआ। हमारी आर्थिक साझेदारी एक जीवंत एनर्जी पार्टनरशिप पर आधारित है। हमने नए क्षेत्रों में व्यापार और निवेश संबंधों को और विविध बनाने पर सहमति व्यक्त की, जिसमें टेक्नोलॉजी, कृषि, स्वास्थ्य, रक्षा, इंफ्रास्ट्रक्चर और पीपल टू पीपल टाइज शामिल है। राष्ट्रपतिः नवंबर मासस्य 8 दिनाङ्कात् 13 दिनाङ्कं यावत् अंगोला बोत्सवाना देशयोः यात्रायामस्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना तेलंगाना राज्यस्य कविनः गीतकारस्य च आन्देश्रीवर्यस्य निधनमालक्ष्य शोकः व्यक्तीकृतः।
सामाजिकसञ्जालीय सन्देशे प्रधानमन्त्रिणा उक्तं यत् आन्देश्वरीवर्यस्य निधनेन देशस्य सांस्कृतिक-बौद्धिक-परिदृश्ये गभीरं शून्यं समापतितम्। तेन प्रोक्तं यत् आन्देश्वरीवर्यस्य विचाराः तेलङ्गानाराज्यस्य आत्मानं प्रतिबिम्बयन्ति। स च एकः महान् कविः चिन्तकश्च आसीत्। प्रधानमन्त्रिणा आन्देश्वरीवर्यस्य शोकाकुलपरिवारस्य सदस्येभ्यः प्रशंसकेभ्यश्च स्वीया संवेदना प्रकटिता। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। रक्षामन्त्रिणा राजनाथसिंहेन अद्य प्रोक्तं यत् भारतेन 2000तमस्य चतुर्विंशे-पञ्चविंशे च वर्षे प्रायः 1,50,000,000,000 रक्षोत्पादनं स्वायत्तीकृतम्। एतस्मिन् तावत् रक्षा सार्वजनिकक्षेत्रोपक्रमाणाम् आहत्य 71.6% योगदानं वर्तते। मन्त्रिणा तावत् नवदिल्लीस्थे विश्वव्यापारकेन्द्रे अत्याधुनिककेन्द्रीयसौविध्यस्य रक्षा सार्वजनिकक्षेत्रोपक्रमभवनस्य उद्घाटनानन्तरम् एतानि वक्तव्यानि प्रदत्तानि। तेन एतदपि प्रोक्तं यत् रक्षानिर्यातेन 95,600,कोटिरूप्यकाणां स्तरः संस्पृष्टः, येन भारतस्य स्वदेशीयप्रणाल्यां वैश्विकविश्वासः रेखाङ्कितो भवति। तेन प्रोक्तं यत् मेड इन इंडिया रक्षा उत्पादैः वैश्विकं सम्मानं प्राप्नोति। रक्षामन्त्रिणा भारतस्य वैश्विक रक्षाकेन्द्रत्वेन निर्माणार्थं स्वदेशीकरणस्य निर्यातस्य च संवर्धनाय आग्रहः कृतः। केन्द्रीय गृहमन्त्री एवं सहकारिता मन्त्री अमित शाहः अवदत् यत् नगरीय सहकारी बैंक संस्थाभिः यत्नशीलयूनां सहैव समाजस्य वञ्चितवर्गाणां सशक्तीकरणार्थम् अग्रे आगन्तव्यम्। सः अद्य नवदिल्ल्यां नगरीय सहकारी ऋणक्षेत्रे आयोजिते अन्ताराष्ट्रिय सम्मेलने 25,200तमस्य सहकारी कुम्भस्य उद्घाटनम् अकरोत्। अत्रावसरे श्री शाहः अवदत् राष्ट्रिय नगरीय सहकारी बैंक ऋणसमितयः सहैव नगरीय संघटनैः नैतिक दिशानिर्देशाः प्रकाशयितव्याः, येषाम् आधारेण प्रत्येकं नगरीय सहकारी बैंकः स्वस्य वित्तीय आधाराय नूतनस्वरूपं प्रदद्यात्। सः प्रावोचत् यत् अस्योद्देश्यं तावत् सहकारितां दृढीकृत्य समाजस्य वञ्चितवर्गाणाम् उत्थानं वर्तते। अवसरेऽस्मिन् श्री शाहेन अमूल इफ्को संस्थयोः कृते अन्ताराष्ट्रिय सहकारी गठबन्धनस्य विश्वश्रेण्यां शीर्षस्थानद्वयोः प्राप्तये शुभकामना प्रकल्पिता। हमारे देश की दो I would like to extend my heartfelt congratulations and best wishes to two renowned cooperatives of our country, Amul and IFFCO. The International Cooperative Alliance has placed Amul at the first position in the world rankings, and the second position has also been secured by India's own cooperative, IFFCO. This shows that even today, the concept of cooperatives has not become obsolete. आज भी कोऑपरेटिव का कंसेप्ट कालबाह्य नहीं हुई। जम्मूकश्मीर हरियाणा आरक्षकाणाम् एकेन दलेन हरियाणाराज्यस्य फरीदाबाद नगरात् विस्फोटकानि शस्त्राणि च अधिगृहीतानि। फरीदाबादस्य आरक्षकायुक्तः सत्येन्द्रकुमारगुप्तः अद्य वार्ताहरान् सूचितवान् यत् हरियाणा आरक्षकाणां जम्मूकश्मीर आरक्षकाणां च मध्ये प्रचलिते संयुक्ताभियाने एकः अभियुक्तः डॉक्टर मुजम्मिलः निगडितः। शस्त्राणाम् अधिग्रहणं तदा सञ्जातं यदा कतिपयेभ्यः दिनेभ्यः पूर्वम् आरक्षकविभागेन उत्तरप्रदेशस्य सहारनपुरनगरात् एकः कश्मीरी चिकित्सकः श्रीनगरे आतङ्कवादी संगठनस्य जैशे मोहम्मदस्य समर्थने भित्तिपत्रस्य स्थापनस्य समये निगृहीतः। भारत ऋतुविभागेन अद्य केरले माहे च अतिवृष्टिः मेघगर्जनं च भविष्यति इति पूर्वानुमानं कृतम्। कनिष्ठमहिला हॉकी क्रीडायां ज्योतिसिंहः भारतीयदलस्य नेतृत्वं निरन्तरं करिष्यति। हॉकी इंडिया इत्यनेन अद्य आगामी FIH महिला कनिष्ठ हॉकी विश्वचषक क्रीडायाः कृते 20 सदस्यात्मकस्य दलस्य घोषणा कृता। एषा प्रतिस्पर्धा चिली देशस्य सैंटियागो नगरे नवंबर मासस्य 25 दिनाङ्कात् दिसंबर मासस्य 13 दिनाङ्कपर्यन्तं भविष्यति। इति वार्ताः।